ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे आदौ तावत् अस्माभिः वार्तिकं पठितम् उत्तरपदलोपे न इति। नाम तत्र उत्तरपदलोपः यदा जातः भवति तदा प्रत्ययस्थातकात् पूर्वस्यावेदाप्यः सुपः इति यत् इत्थं प्राप्तं भवति तन्न भवति इति। तत्र देवदत्तिका इति शब्दे तत्र मूलतः देवदत्त इति शब्दः यः भवति तस्य शब्दस्य समस्तपदस्य दत्त इति यद् उत्तरपदत्वेन तत्र भवति तस्य उत्तरपदभूतस्य दत्त इत्येतस्य अनजादौ च विभाषालोपो वक्तव्यः इति वार्तिके इति तत्र वार्तिकेन नाम ठाजादा ऊर्ध्वं द्वितीयादचः इत्यत्र इदं वार्तिकं पठ्यते। एतेन वार्तिकेन दत्त इत्यस्य लोपः भवति। अतः तत्र देव इत्येव अवशिष्यते। स्वार्थे कप्रत्ययः भवति। कप्रत्ययः आदौ अत्र क्रियते। तदनन्तरम् अत्र इत्थम् एतेन निषिध्यते उत्तरपदलोपेन इत्यनेन। ततः क्षिपकादीनाञ्चन इति वार्तिकम् अस्माभिः पठितं। क्षिपकादिगणे पठितानां शब्दानामपि प्रत्ययस्थातकात् इत्यादिसूत्रेण प्राप्तम् इत्थं न भवति इति। अतः क्षिपका, ध्रुवका, कन्यका, चटका इत्यादीनि रूपाणि अस्माभिः तत्र दृष्टानि। अयञ्च गणः आकृतिगणः भवति इति कृत्वा अलका, इष्टका इत्यादीनि अपि रूपाणि अत्र सिद्ध्यन्ति इत्युक्तम्। तदनन्तरं वार्तिकम् अस्माभिः पठितं तारका ज्योतिषी इति। तत्र ज्योतिरर्थे तारक इति शब्दाट्टापि इत्थं न भवति। प्रत्ययस्थातकात् इत्यनेन प्राप्तम् इत्थं न भवति। तारका इत्येव रूपं भवति। तद्भिन्नार्थे तु इत्थं भवति। अतः तत्र मूले उक्तम् अन्यत्र तारिका इति। ततः वार्तिकम् अस्माभिः पठितं वर्णका तान्तवे इति। तत्र वर्णका इति शब्दः यः भवति तस्मिन् शब्दे अपि इत्त्वाभावः निपात्यते तान्तवार्थे गम्यमाने। तान्तवार्थात् भिन्नः अर्थः यदि तर्हि तु वर्णिका इत्येव भवति इति तत्र उक्तम्। ततः अग्रे वार्तिकं पठितं वर्तका शकुनौ प्राचां। नाम प्राचां मते पक्षिण्यर्थे गम्यमाने तत्र वर्तका इत्येतस्मिन् शब्दे अपि इत्थं न भवति। अतः तत्रापि परन्तु प्राचां मते इदम् उदीचां तु वर्तिका इत्येव भवति इति तत्र उक्तम्। तदनन्तरम् अष्टका पितृदेवत्ये इति वार्तिकं पठितं। पितृदेवत्यार्थे गम्यमाने अष्टका इति शब्दे तत्र इत्थं न भवति। प्रत्ययस्थातकात् इत्यनेन प्राप्तम् इत्थं न भवति। अष्टका इत्येव भवति। ततः उक्तम् अष्टिकान्या। नाम अष्टिका इति तु भिन्नं भवति इति। अतः तत्र अर्थभेदः भवति। यतः पाणिनेः अष्टिका अर्थात् तत्र अष्टौ अध्यायाः यस्यां वर्तन्ते तादृशी एषा अष्टिका, अष्टाध्यायी इति भावः। तदनन्तरं सूतका, पुत्रिका, वृन्दारकाणां वेति वक्तव्यं। तत्र वा अ इति वक्तव्यम् इति छेदः वर्तते इति उक्तं। नाम एतेन विकल्पेन इकारस्य अत्वं विधीयते। पक्षे इकारः तथैव तिष्ठति इति भावः। अतः तत्र उक्तं मूलेव अर्थः उक्तः कालपूर्वस्य अकारादेशः वा इत्यर्थः। तस्य फलं तु पुत्रिकाशब्दे ङीनः
ईवर्णस्य पक्षे अकारः भवतु इति प्रयोजनं तत्र दृष्टम्। अन्यत्र इत्वबाधनार्थम् अकारस्य एव पक्षे अकारः अपि विधीयते, अतः सर्वत्र रूपद्वयम् अत्र भवति। सूतका सूतिका, पुत्रका पुत्रिका, वृन्दारका वृन्दारिका इत्येवं रीत्या रूपाणि अत्र भवन्ति। सम्यक्। ततः उदीचामातस्थाने यकपूर्वायाः इति सूत्रम् अस्माभिः आरब्धम्। अस्य केवलः पदपरिचयः एव गतपाठे अस्माभिः प्राप्तः वर्तते। अत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। वृन्दम् अस्यास्ति इति मत्वर्थे शृङ्गवृन्दाभ्यामारकन् इति आरकन् प्रत्ययः अमरेण तावत् देवतावाची वृन्दारकशब्दः अमरा निर्जरा देवाः इत्यादिना पुल्लिङ्गेषु अनुक्रान्तः। रूपिवाची मुख्यवाची च त्रिलिङ्गः त्रिषूत्तरपदेत्युपक्रम्य वृन्दारकौ रूपिमुख्यौ इत्यमरः। स्त्रियाण्टाप् अत्राप्येकारस्य अत्वाभावपक्षे इत्वम् उदीचामातः इति। उदीचामातः इत्यस्य आरम्भः केवलः कृतः। अयं दशमः पाठः स्त्रीप्रत्ययप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् एकादशः पाठः अस्माकं क्रमे स्त्रीप्रत्ययप्रकरणस्य आरब्धो भवति। तत्र एकादशे अस्मिन् पाठे उदीचामातस्थाने यकपूर्वायाः इति सूत्रं पठनीयं वर्तते। पदपरिचयः गतपाठे प्राप्तः। व्याख्याता तत्र विग्रहम् अनुवर्तनं च कथयन्नस्ति। आदौ तु कथयति प्रत्ययस्थात् इति सूत्रम् अनुवर्तते। प्रत्ययस्थात् कालपूर्वस्यादिदाप्यसुपः इति तस्य अनुवर्तनं भवति। यकपूर्वायाः इत्यस्य विग्रहं करोति। यश्च कश्च यकौ तौ पूर्वौ यस्याः इति विग्रहः। नाम एवं रीत्या इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिसमासः अत्र वर्तते इत्यर्थः। अग्रे कथयति यकेति वर्णग्रहणम् अकारौ उच्चारणार्थौ। नाम यक इति आभ्यां य इति व्यञ्जनं क इत्यनेन क इति व्यञ्जनं ग्राह्यं। तत्र उच्चारणसौकर्यार्थम् अकारः उभयत्रापि उच्चारणार्थकः वर्तते इति भावः। अग्रे कथयति यकपूर्वायाः इत्येतत् आतः इत्येतस्य विशेषणम्। एवं खलु, आतः इति विशेष्यपदं वर्तते, तस्येदं विशेषणं भवति यकपूर्वायाः इति। कथयति तेन अर्थगतं स्त्रीत्वम् आकरे आरोप्य यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशः इति। क्षन्तव्यः, आकरे इति न आकारे। कथयति तेन अर्थगतं स्त्रीत्वं यद् अस्ति आकारे आरोप्य, नाम आकारे आरोप्यते। यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशः नाम आकारः कीदृशः अपेक्षितः। आतः इति तत्र तप्रकरणमस्ति खलु, कीदृशः आ इति अपेक्षितः। स्त्रीलिङ्गस्थः एव आ इति, नाम टाप् चाप् डाप् इत्येतेभ्यः, टाप् डाप् चाप् इत्येतेभ्यः लब्धः यः आ सः एव अपेक्षितः। प्रकारान्तरेण आयातः आ तु नापेक्षितः इति भावः। कथयति तेन आकारस्य स्त्रीवाचकत्वं लभ्यते इति। अतः एव यकपूर्वायाः इति उक्तवान् इति भावः।
अन्यथा यकपूर्वस्य इति वा किमपि वदति स्म। यदि आकारस्य स्त्रीत्वविद्यमानत्वं नेष्टं स्यात् तदाह यकपूर्वस्येत्यादिना तत्र सूत्रार्थं कथयति। मूले पश्यामः, सूत्रार्थः द्रष्टव्यः। यकपूर्वस्य स्त्रीप्रत्ययाकारस्य स्थाने स्त्रीप्रत्ययभूतः यः आ इति सः यकपूर्वः स्यात्। नाम यकारात् पूर्वः स्यात् अथवा नैव, तस्मात् पूर्वः यकारः स्यात् अथवा ककारः स्यात् इति भावः। तादृशस्य आ इत्येतस्य स्थाने कथयति तस्य कात् पूर्वस्य, सः ककारात् पूर्वमपि अपेक्षितः, सम्यक्। इदु वा स्यादापि परे, तस्य इदादेशः भवति कदा? यदा परतः आप् भवति तदा। व्याख्याता कथयति उदीचां ग्रहणं विकल्पार्थमेव उदीचामहतः इति कथयति खलु। अतः तेषां ग्रहणमत्र विकल्पार्थं वर्तते, न तु देशतः व्यवस्थार्थं। देशविशेषस्य व्यवस्थायाः कथनाय इदं नास्ति, परन्तु विकल्पार्थमेव वर्तते। कथयति इति नवेति विभाषा इति सूत्रे भाष्ये स्पष्टं। भाष्यकारेण नवेति विभाषा इत्यत्र इदम् उक्तं वर्तते इति भावः। कथयति न च षष्ठीस्थाने योगा इत्येव सिद्धेः। इह स्थाने ग्रहणं व्यर्थमिति वाच्यम्। इदानीं कश्चन विचारः अत्र आरब्धः। नाम षष्ठीस्थाने योगा इति आतः इत्यत्र षष्ठी इति उच्यमानम् अस्ति खलु। तर्हि स्थाने इत्येतस्य ग्रहणस्य अपेक्षा का वा न वा? स्थाने इत्येतस्य तु ग्रहणस्य अपेक्षा एव नास्ति। तथापि स्थाने इति ग्रहणं कुतः क्रियते? स्थाने इति ग्रहणं व्यर्थं खलु इति न वक्तव्यं। कुतः? तत्र कारणं कथयति अनुवादे परिभाषाणाम् अनुपस्थितेः। यत्र अनुवादः क्रियमाणः भवति तत्र परिभाषाः नोपतिष्ठन्ते इति। एतादृशः विषयः क्वचित् संज्ञाप्रकरणे अस्माभिः चर्चितः इति स्मरामि। अनुवादे परिभाषाणाम् उपस्थितिः न भवति इत्येतस्य प्रयोजनं तु मूले प्रायः एतावता नागतं। यत्र आगमिष्यति तत्र द्रक्ष्यामः। भवतु। यत्र अनुवादः क्रियमाणः भवति तत्र परिभाषाः नोपतिष्ठन्ते। अनुवादः नाम तत्र पुनरुक्तिविशेषः अथवा उक्तस्य पुनः कथनं, वाचारम्भमात्रत्वम् अपि तत्र अनुवादः इति उच्यते। अतः यत्र क्वचित् केनापि सूत्रेण किमपि उक्तं भवति तदेव अन्येनापि सूत्रेण अनूद्यमानं भवति, नाम उच्यमानं भवति। तादृशसन्दर्भे परिभाषाः नोपतिष्ठन्ते। तत्रापि तथा न, परिभाषाणाम् अनुपस्थित्या लक्ष्यविशेषः अथवा प्रयोजनविशेषः एव तत्रापि इष्टः भवति। तस्य चर्चा यदा करिष्यते तदा द्रक्ष्यामः। अत्रापि तथैव वर्तते। नाम इत्वादिकार्यं यद् वर्तते तस्य कार्यविधानस्य अनुवादः एव अत्र क्रियमाणः वर्तते। पुनः तादृशं कार्यमेव अत्र उच्यमानं वर्तते, इत्वाख्यं कार्यम्। अतः तत्र षष्ठीस्थाने योगः इति नोपतिष्ठते। कुतः? स्थाने इति ग्रहणात् ज्ञायते। स्थाने इति ग्रहणेन तु षष्ठीस्थाने योगः इत्यनेन यदुच्यते तस्य अर्थः अत्र लब्धः भवति। यद्यपि षष्ठीस्थाने योगः इति परिभाषायाः अनुपस्थित्या अत्र काचित् हानिः न स्यादपि, परन्तु नूनमेव क्वचित् सिद्धान्तान्तरम् आवश्यकर्तं स्यादेव। लक्ष्यान्तरसिद्धिः तत्र कृता स्यादेव। तत्तु तस्य आवश्यकता यत्र भविष्यति तत्र द्रक्ष्यामः। अतः स्थाने ग्रहणस्य अत्र प्रयोजनं वर्तते। तदेव कथयन् अस्ति
तत्र इदमेव स्थाने ग्रहणं ज्ञापकं भवति। प्रयोजनमपि किञ्चित् कथयन्नस्ति, अग्रे पश्यामः व्याख्याता। अत एव वृद्धिर्यस्याजामादिस्तद्वृद्धम् इति इत्यत्र यस्यादिः वृद्धिः इति अनुवादे इक् परिभाषा न प्रवर्तते। एवम् सम्यक् तदेव तद्धितेषु क्वचित् पठितम् इति स्मरणम् आसीत्, परन्तु व्याख्याता अत्र सरलीकृत्य अस्माकं सौकर्यार्थं सर्वस्य रहस्यस्य विमोचनमेव कृतम्। एवं खलु? एतेन अस्माकम् अनुवादः नाम कः अत्र विवक्षितः, सोऽपि विषयः स्पष्टः भविष्यति। अत एव नाम अनुवादे परिभाषाणाम् उपस्थितिः न भवति इति कारणादेव वृद्धिर्यस्याजामादिस्तद्वृद्धम् इति खलु उच्यते। नाम यस्य शब्दस्वरूपस्य आदिवर्णः वृद्धिः संज्ञकः भवति, आ ऐ औ इत्येतेषु कश्चन भवति, तस्य शब्दस्य वृद्धसंज्ञा भवति। यथा शाला, शाला इत्यस्य वृद्धसंज्ञा भवति। अतः वृद्धसंज्ञां निमित्तीकृत्य यः प्रत्ययः विधीयते, वृद्धाच्छः, तस्य प्रवृत्तिः भवति शालायां भवः शालीयः इति उदाहरणं तत्र साध्यते। सम्यक्। तर्हि अत्र किं कथयति नाम वृद्धिर्यस्याजामादिस्तद्वृद्धम् इत्यत्र यस्यादिः वृद्धिः नाम यस्य शब्दस्वरूपस्य आदिः वृद्धिः भवति इति अनुवादे नाम एतादृशे अनुकथने इक् परिभाषा न प्रवर्तते। नाम इको गुणवृद्धि इति परिभाषायाः उपस्थितिः न भवति। अत्र अनुवादः वर्तते वृद्धेः, नाम वृद्धिवत् अत्र किञ्चन वचनं कथितं वर्तते, न तु वृद्धिविधानं वर्तते। वृद्धेः अनुवादः वृद्धेः विधानम् उभयमपि भिन्नत्वं भजते, भिन्नविषयः वर्तते। अनुवादः नाम एषा वृद्धिः अस्ति इति कथनम् अनुवादः। साक्षात् वृद्धिः भवतु, मृजेर्वृद्धिः इत्यत्र वृद्धिः नाम विधानम् इत्यर्थः खलु। एषः अथवा यस्य आद्यः वृद्धिवर्णः भवति कश्चन, सः अनुवादः इत्युच्यते। नाम अत्र अस्मिन् शब्दे अयं वर्णः वृद्धिवर्णः भवति, सः वृद्धिवर्णः अस्ति इति कथनम् अनुवादः वर्तते। अतः वृद्धिर्यस्याजामादिस्तद्वृद्धम् इत्यनेन वृद्धिः इति न विधीयते, वृद्धेः विधानं न क्रियते, परन्तु यस्मिन् पदे आद्यः स्वरः वृद्धिवर्णः वर्तते तस्य वृद्धसंज्ञा विधीयते इति भेदः वर्तते। अतः अत्र अनुवादः वर्तते। अनुवादे परिभाषा नाम इको गुणवृद्धिः इति परिभाषा नोपतिष्ठते। यदि सा परिभाषा अत्र उपतिष्ठेत तर्हि यस्य शब्दसमुदायस्य आद्यः स्वरः इक् प्रत्याहारस्थः वर्तते तस्य एव वृद्धिसंज्ञा स्यात् इको गुणवृद्धिः इति परिभाषायाः उपस्थित्या इति अनिष्टः अर्थः लब्धः भवेत्। तथा चेत् शाला इत्यादिषु तु आद्यः स्वरः इक् नास्ति, तत्र तु षकारात् परतः विद्यमानः आकारः अस्ति, अतः छप्रत्ययः अपि न भवति। अतः छप्रत्ययः अपि न स्यात्, इष्टं शालीयः इति प्रयोगः अपि न लभ्येत। एतदर्थमेव अनुवादे नाम तदेव अनुवादे परिभाषाणाम् अनुपस्थितिः इत्युच्यते। तत्र च ज्ञापकम् इदमेव भवति। उदीचामातस्थाने यकपूर्वायाः इत्येतस्मिन् सूत्रे स्थाने इति ग्रहणमेव ज्ञापकं भवति। सम्यक् कथयति तदेव। तत्प्रवृत्तौ तु नाम किं प्रवृत्तौ इको गुणवृद्धिः इति परिभाषा वृद्धिर्यस्याजामादिस्तद्वृद्धम् इत्यत्र वृद्धि श्रवणप्रसङ्गे अपि वृद्धिशब्दश्रवणप्रसङ्गे अपि प्रवर्तेत तर्हि शालाशब्दस्य वृद्धसंज्ञा न स्यात् इति। शालाशब्दः यः वर्तते तस्य वृद्धसंज्ञैव न स्यात्। कथयति शकारात् आकारस्य इक् स्थानित्वाभावात् इति। तदेव शालाशब्दे शकारात् परतः यः आकारः वर्तते सः इक् स्थानिकत्वं न भजते। यतो इकः इति परिभाषा उपस्थिता इति षष्ठ्यन्तं पदम् उपतिष्ठति इति खलु उच्यते।
अतः अस्य आकारस्य इक्त्वम् अपेक्षितम्, इक्त्वं तदा स्थानिवद्भावेन आगन्तुं शक्नुयात्, परन्तु इकः स्थाने सः आकारः नागतः भवति इति कृत्वा वृद्धसंज्ञा न स्यात्। वृद्धसंज्ञाभावे किं न स्यात् तदपि अग्रे कथयन्नस्ति, मया उक्तमेव, तथापि व्याख्यातुः भाषया अपि पश्यामः। ततश्च शालीय इति वृद्धाच्छः इति छः न स्यात्। औपगवीय इत्यादावेव स्यादित्यलम् इति। उपगु तत्र उ इति इक् रूपः, इग्रूपः वर्तते, तस्य एव उपगु इति शब्दस्य एव वृद्धसंज्ञा स्यात्। तत्रैव विद्यमानस्य तस्य आद्यस्य उवर्णस्य वृद्धिरपि स्यात्। सम्यक्। इत्यलं नाम अलम् एतावता इति, नाम स्थाने ग्रहणेन अलम्। अन्यथु अस्य उदाहरणानि तु द्रष्टव्यानि वर्तन्ते। अतः अनुवादे परिभाषाणाम् उपस्थितिर्न भवति इति वस्तुतः अस्माभिः नियमः अत्र पूर्णतया ज्ञातः। स्थाने ग्रहणेन तद् ज्ञाप्यते। वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति च तत्र स्थलानि उक्तान्येव, नाम विप्रतिपत्तिस्थलानि उक्तान्येव। शालीयः इत्यादीनि रूपाणि न च भवन्ति। तदेव तद्धितेषु अयं विषयः इतोपि विस्तरेण ज्ञास्यते, परन्तु अत्र श्रुतस्यास्य विषयस्य कश्चन संस्कारः तत्रापि अस्माकं स्थास्यत्येव। भवतु। आम्, अग्रे कथयति। केण इति ह्रस्वः इति मूले उक्तं खलु, केणः इति ह्रस्वः, परन्तु क्व ह्रस्वः? इदं सूत्रं तु अग्रे पठिष्यते इति उक्तमेव, समासेषु पठिष्यते। नाम उदाहरणं किम् अस्ति? उदाहरणमत्र अस्माभिः 4 उदाहरणानि साधनीयानि। यपूर्वकस्य आर्यका आर्यिका, कपूर्वकस्य चटका चटकिका, चटकका चटकिका इति रूपद्वयं च। तत्र आद्यं कथयति। आर्याशब्दात् स्वार्थिके कप्रत्यये। आर्य इत्येतस्मात् शब्दात् स्वार्थे कप्रत्ययो भवति। का स्थितिः जायते? आर्याक कथयति। यकाराकारस्य केणः इति ह्रस्वः किं जातम्? आर्यका इति लब्धं। सम्यक्। पुनश्चापि नाम आदौ आर्य शब्दात् टाप् भवति, इतोपि नाम आर्याशब्दादपि पूर्वं यदि गच्छामः तर्हि आर्य इति शब्दात् अदन्तत्वात् अदन्तलक्षण टाप् भवति। सम्यक्, समीचीनं। ततः आर्यका इति जायते। सम्यक्। पुनश्चापि कथयति। पुनश्चापि आर्यका इति लब्धं खलु। अग्रे कथयति। यत्र यकाराद् अकारस्य तत्र, यत्र इति न तत्र यकारात् अकारस्य आकारस्थानिकत्वात् इत्वविकल्पः, द्रित्वविकल्पः इति जातं वर्तते। भवतां पुस्तके अपि यदि अयं दोषः वर्तते तत्र रेफः वारणीयः। सम्यक्। इत्वविकल्पः। ततः कथयति अग्रे। प्रत्ययस्थात् इति नित्यस्य इत्वस्य अपवादः। प्रत्ययस्थात्कातपूर्वस्य आदिदाप्यसुपः इत्यनेन नित्यतयैव इत्वं प्राप्यमाणम् आसीत्, परन्तु तत् प्रबाध्य अत्र विकल्पेन इत्वमुच्यते इति भावः। समीचीनं। तदाह आर्यका आर्यिका। सम्यक्। अतः पक्षे इत्वं भवति, पक्षे इत्वं न भवति इति। सम्यक्। अत्र आकारस्य स्थाने अकारादेशश्चापि अस्माभिः केणः इत्यनेन दृष्टः एव। अग्रे कथयति। अकारपूर्वस्य उदाहरणमिदं, नाम नैव यकारपूर्वस्य उदाहरणमिदं। किम्? आर्यका आर्यिका इति कथयति। अथ ककारपूर्वस्य उदाहरति। यकापूर्वायाः इत्युक्तं खलु। अतः ककारपूर्वस्य उदाहरणम् अधुना पश्यामः। चटकका चटकिकेति कथयति। चटका शब्दात् स्वार्थे कः? इतोपि मूलतः चटक इति अकारान्तः शब्दः भवति।
तस्मात् टाप् चटका तस्मात् स्वार्थे कप् प्रत्ययः चटका का इति जायते एवं खलु। केणः इति ह्रस्वः सम्यक्। तत्र चटकाक इति आसीत् खलु, चटकका इति जातं, पुनश्टाप् इति कथयति। चटकका कथयति इत्वविकल्पिति भावः, नाम उदीचामातस्थाने यकपूर्वायाः इत्यनेन विकल्पेन इत्वं भवति। अतः चटकका चटकिका इति रूपद्वयं लब्धं भवति। सम्यक्। इति अस्ति कश्चन विशेषः अत्र, एवं खलु। अग्रे इदानीं प्रत्युदाहरणानि उच्यमानानि सन्ति। अग्रे प्रत्युदाहरणविषये चिन्तनं कुर्मः। आम्, साङ्काशिकेति मूले किमुक्तम्? आतः किम् इति। नाम उदीचामातः, नाम आतः, तत्र आ इत्येतस्मादेव तप्रकरणं विधाय पञ्चम्यन्तं कुतः, एवं खलु। अतः कथयति साङ्काश्ये भवा साङ्काशिका। कथयति सङ्काशेन निर्वृत्तं नगरं साङ्काश्यं। कथयति उञ्छणकठ, तत्र सूत्रमस्ति अग्रे, उञ्छणकठ जलसेनिर्ढेणे भक्पमीयं कक्कटकोरिहणकृशाश्वर्ष्य कुमुदकाश इत्यादि सुदीर्घं सूत्रं वर्तते। अष्टाध्याय्यां द्वितीयं सूत्रं दीर्घतमेषु सूत्रेषु। प्रथमं तु अचतुरो विचतुरो इत्यादि सूत्रं वर्तते, तच्च समासप्रपञ्चने पठिष्यते समासान्तेषु। आम्, किं कथयति? सङ्काशेन निर्वृत्तं नगरं साङ्काश्यम्। उञ्छणकठ इत्यादिना सङ्काशादिभ्यो ण्यः कस्मिन् अर्थे? सङ्काशेन निर्वृत्तम् इति। चातुरर्थिकप्रकरणे इदं सूत्रम् अग्रे पठिष्यते। ण्यप्रत्ययः सङ्काश य ण्य इत्यस्य य अवशिष्यते। णित् अस्ति, अतः आदिवृद्धिः भवति केन? तद्धितेषु चामादेः इत्यनेन। अतः साङ्काश्य य, यस्य इति अकारलोपः। साङ्काश्य नैव साङ्काश्य सङ्काशशब्दात् ऋणिया आसीत् खलु, एवमेवं साङ्काश य इति जातं खलु। इदानीं षकारोत्तरवर्ती यः अकारः तस्य लोपः, साङ्काश्य य साङ्काश्य। ततः कथयति यस्येति इति अकारलोपः, यस्येति इत्यनेन अकारस्य लोपः भवति। साङ्काश्य य साङ्काश्य। सम्यक्। अग्रे कथयति साङ्काश्यशब्दात् भवार्थे धन्वयोपधात् मुञ् इति सूत्रमग्रे पठिष्यते तद्धितेषु एव। तेन सूत्रेण वुञ् इति प्रत्ययो भवति। अतः साङ्काश्य वु स्थाने अकादेशः केन? योरनाकौ। सम्यक्। अतः साङ्काश्य अक। अग्रे कथयति यस्येत्यकारलोपः, नाम साङ्काश्य अक इत्यवस्थायां साङ्काश्य इत्यत्र यकारोत्तरवर्ती यः अकारः तस्य लोपः। साङ्काश्य य अक साङ्काश्यक। सम्यक्। टाप् साङ्काश्यक। कथयति प्रत्यस्थात्कात् इति नित्यम् इत्वं साङ्काशिका। कथयति इह यकारात् अकारस्य आकारस्थानिकत्वाभावात् इत्वविकल्पो न भवति। यकारात् परतः अत्र यः अकारः श्रूयमाणः वर्तते सः केणः इत्यनेन ह्रस्वविधानेन ह्रस्वत्वेन नाम ह्रस्वविधानद्वारा ह्रस्वत्वेन न लब्धः वर्तते। नाम सः पूर्वम् आरूपः नासीत्। सम्यक्। अतः इत्वविकल्पः न भवति इति उच्यते, इति भावः इत्युक्तं। सम्यक्। अग्रे कथयति ननु स्त्रीबोधकस्य अतः इद्वा स्यात् इत्येव अस्तु। एवं खलु।
आतः इति मास्तु, नाम उदीजामातस्थाने यकपूर्वायाः इत्यत्र स्त्रीबोधकः यः अकारः वर्तते तस्य अकारस्य स्थाने इत्त्वं विकल्पेन भवतु इत्येव वदन्तु। आतः इति ग्रहणं मास्तु। कथयति साङ्काश्यकाशब्दे यकारात् अकारस्य उयादेशावयवत्वेन, खलु साङ्काश्यक इति शब्दे यकारात् अकारः यः वर्तते उयादेशावयवत् नाम उयादेशस्य अवयवत्वेन सह तत्र श्रूयते, यतोहि ऊस्थाने एव अकादेशः क्रियते खलु। कथयति स्त्रीबोधकत्वाभावात् इति चेत्, नाम तस्य स्त्रीबोधकत्वं न भवति इति चेत् तर्ह्यातः इति स्पष्टार्थम् इत्याहुः। एवं यदि कोऽपि व्याख्याति तर्हि आतः इति स्पष्टार्थं, नाम स्पष्टप्रतिपत्त्यर्थं तत्र ग्रहणं कृतं वर्तते इति भावः। अतः अयमस्ति अत्र कश्चन विशेषः, वा न वा? एवं किल? तदेव पूर्वं साङ्काश्य इति शब्दः खलु साधितः, तत्र यकारात् यः परतः अकारः सः आकारस्थानिकत्वात् न लभ्यते, अतः तस्य इत्त्वं न भवति इत्युक्तं। परन्तु तत्र पूर्वपक्षः योजितः, नाम अतः इद्वा इत्येव, नाम स्त्रीबोधकस्य अतः इद्वा स्यात्। साङ्काश्य इत्येतस्मिन् शब्दे तु यकारात् परतः विद्यमानः यः अकारः वर्तते तस्य उयादेशावयवत्वेन स्त्रीबोधकत्वाभावात्, नाम स्त्रीबोधकत्वाभावात् तत्र इत्त्वं न प्रवृत्तं भविष्यत्येव। अतः का वा क्षतिः? सत्यं भवता सम्यगेव उच्यते, भवतः वचनमपि निराकर्तुं न शक्यते इति सिद्धान्तिना उच्यते। परन्तु तथा यदि भवान् अङ्गीकरोषि, तथा प्रतिपादयति यदि, तर्हि आतः इति स्पष्टार्थमेव सूत्रकारेण उक्तं वर्तते इत्येव विचिन्त्य अस्माभिः अत्र निर्वाहः कर्तव्यः इति भावः। सम्यक्। ततः अग्रे कथयति अश्विकेति। यक इति किम्? अश्विका इति मूले उक्तं खलु। कथयति अश्वाशब्दात् कः? केणः इति ह्रस्वः पुनश्टात् अश्वा, अश्वका, अश्वाक इति भवति खलु। केणः इत्यनेन आ इत्यस्य ह्रस्वे सति अश्वका इति जायते। कथयति अश्वका शब्दः। कथयति अत्र अकारस्य आकारस्थानिकत्वे अपि यकपूर्वकत्वाभावात्, यकपूर्वकत्वं नास्ति। अस्मात् पूर्वं यकारः नास्ति, यकपूर्वकत्वाभावात् इत्त्वविकल्पो न, किन्तु प्रत्ययस्थात्कात् इति नित्यमित्वमिति भावः। प्रत्ययस्थात्कात् पूर्वस्य आप्यसुबत्यनेन नित्यतया इत्त्वमेव भवति इति भावः। सम्यक्। अग्रे उच्यते स्त्रीप्रत्यय इति किमिति। मूले स्त्रीप्रत्यय इति किम्? कथयति यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशलब्धं स्त्रीप्रत्ययस्येति किमर्थमिति प्रश्नः। यकपूर्वायाः इति स्त्रीत्वेन निर्देशः कृतः खलु। तत् स्त्रीत्वेन निर्देशः यः कृतः तत्कारणादेव स्त्रीप्रत्यय आकारस्य स्थाने यः अकारः इति अर्थः तत्कारणेनैव खलु लब्धः। तत् कुतः इति प्रश्नः। तत्र प्रत्युदाहरति मूले शुभञ्याति इति शुभञ्याः इति, एवं खलु। तत्र कथयति शुभमिति मान्तम् अव्ययं। स्वरादिषु पठितम् अस्माभिः, अथवा अव्ययप्रकरणे क्वचित् पठितं, भवन्तः स्मरेयुः। तन्मान्तम् अव्ययं कथयति तस्मिन् उपपदे या प्रापणे इति धातोः अन्येभ्योपदृश्यते इति विच् शुभं
या विच् कथयति शुभं या शब्दात् नाम शुभम् इत्यत्र विद्यमानः यः मकारः तस्य अनुस्वारः भवति। तदेव कथयति शुभं या शब्दात् स्वार्थे कः शुभं या क कथयति केणः इति ह्रस्वः शुभं यक टाप् शुभं यका शब्दः कथयति अत्र यकारस्य धात्ववयवस्य स्त्रीवाचकत्वाभावात् इत्वविकल्पो न। एवं खलु यकारः यः वर्तते सः धात्ववयवभूतः वर्तते वा न वा इत्यस्ति खलु। नाम स्त्रीवाचकत्वाभावात् इत्वविकल्पो न तस्य स्त्रीवाचकत्वं नास्ति धातोः अवयवभूतः सः यकारः वर्तते इति वा न वा। अतः इत्वविकल्पोऽपि न भवति किन्तु कथयति किन्तु प्रत्ययस्थातकात् इति नित्यमेव इत्वमिति भावः नित्यतैव इत्वमत्र भवति इति कथयति यकपूर्वे धात्वन्तप्रतिषेधः इति वार्तिकम् अर्थतः सङ्गृह्णाति एवं नाम स्त्रीप्रत्ययः इति किम् इति शुभं याति इति वा न वा शुभं याः इति एतस्य उदाहरणस्य अस्माभिः सिद्धिः दृष्टा एवं खलु स्त्रीप्रत्ययाकारस्य स्थाने इति खलु उच्यते शुभं या इत्यत्र विद्यमानः यः आकारः या इति सः धातोः आकारः वर्तते न तु स्त्रीप्रत्ययभूतः इति भावः सम्यक् इति व्याख्यातुः अभिप्रायः मूले च वक्तुम् इष्टम् अस्ति ग्रन्थकारेण। अन्यथा शुभञ्यका इति अकारयुक्तमेव रूपम् अनिष्टं भवति स्म शुभञ्यिका इति अपेक्षितं सम्यक्। ततः यकपूर्वे धात्वन्तप्रतिषेधः इति किञ्चन वार्तिकं पठितं वर्तते भाष्यादिषु तद्वार्तिकम् अर्थतः सङ्गृह्णाति नाम तस्य वार्तिकस्य सङ्ग्रहम् अत्र करोति इति भावः। किं कथयति इति चेत् व्याख्याता इङ्गितं करोति धात्वन्तयकोस्तु नित्यम् इति मूले पश्यामः धात्वन्तयकोस्तु नित्यं कोऽर्थः व्याख्याता कथयति यश्च कश्च इति विग्रहः नाम धात्वन्तयकोः तत्र धातोः अन्तौ धात्वन्तौ धात्वन्तौ च एतौ यकौ च धात्वन्तयकौ तयोः धात्वन्तयकोः तत्र यकोः इत्यत्रापि विग्रहः यश्च कश्च यकौ तयोः यकोः एवम् अतः धात्वन्तयकोः इत्यत्र पदद्वयं वर्तते धात्वन्त इति यक इति च यक इति च इत्यनयोः द्वयोः समासः कृतः वर्तते सम्यक्। कथयति व्याख्याता धात्वन्तरयकारककारयोः उपरि विद्यमानस्य अकारस्य नित्यम् इत्वं न तु विकल्पः इत्यर्थः इति अस्ति। धात्वन्तयकारककारयोः उपरि नाम धातोः अन्ते विद्यमानः यः यकारः यश्च ककारः तस्मात् यकारात् अथवा ककारात् उपरि अग्रे किमुक्तं विद्यमानस्य अकारस्य यः उपरि नाम अग्रे इति अर्थे प्रयुक्तं वर्तते विद्यमानस्य अकारस्य नाम यः अकारः विद्यमानः भवति तस्य नित्यतया इत्वं भवति न तु विकल्पः इत्यर्थः। धातोः अन्ते यदि यकारः अकारः यकोस्तु इति उक्तं खलु यकारः धात्वन्त यकोस्तु नित्यम् इति खलु अतः नित्यतया अत्र भवति इति उदाहरणे स्फुटत्वं भविष्यति पश्यन्तु सुनैकेति कथयति णीय धातोः पचाद्यच् णीय प्रापणे इति धातुः
धात्वादेशस्य इत्यनेन णकारस्य नकारः भवति नी इति अवशिष्यते, अतः अच् इति प्रत्ययो भवति। नी अ। सम्यक्। अग्रे कथयति सार्वधातुकार्धधातुकयोः इति गुणे अयादेशे नयशब्दः। वानपः। अतः सुशोभना नयः यस्याः सा सुनया इति विग्रहः क्रियते। ततः स्वार्थे कः, सुनया का। सम्यक्। केणः इति ह्रस्वः। सुनयका, पुनष्टाप् सुनयका। सुनयका शब्दः कथयति अत्र यकारस्य धात्वन्तत्वात् न ततः परस्य यकारस्य इत्वविकल्पः। यकारः यः वर्तते सः धातोः अन्ते वर्तते, अतः यतोहि नी इत्यस्यैव गुणः कृतः वर्तते, तस्यैव ए इति आगतः, तस्यैव अयादेशः जातः, अतः धातोः अन्ते विद्यमानः एषः यकारः भवति। अतः कृत्वा एव धात्वन्तत्वात् न ततः परस्य अकारस्य इत्वविकल्पः, नाम ततः परतः यः अकारः भवति तस्य अकारस्य इत्वविकल्पः न भवति। किन्तु प्रत्ययस्थातकातपूर्वस्यादाप्यसुभः इति नित्यमित्वमिति भावः, परन्तु नित्यतया एव अत्र इत्वं भवति इति उच्यते। अतः एव धात्वन्तयकोस्तु नित्यम् इत्युक्तम्। मानव इति तु यकारककारयोः उपरि विद्यमानस्य अकारस्य नित्यमित्वम् इत्युक्तं खलु, न तु विकल्पः। तत्र यकारात् उपरि नाम यकारात् अग्रे विद्यमानस्य अकारस्य नित्यतया इत्वस्य उदाहरणम्। इदानीं ककारात् परतः विद्यमानस्य अकारस्य नित्यतया इत्वस्य उदाहरणम् अग्रे उच्यमानं वर्तते। तच्च सुपाकिकेति इत्यस्ति। एवं खलु। सुपाकिका कथयति पचधातोः घञ् नाम पचधातुः भवति, ततः घञ् इति प्रत्ययः भवति। पच् अ घञ् भवति, नाम घञः अ अवशिष्यते, सः ञित् वर्तते, अतः अतोपधायाः इत्यनेन उपधावृत्तिः पाच अ। सम्यक्। ततः चजोः कुघिण्यतोः इति चकारस्य कुत्वे पाक उपधावृद्धौ आम् एषः उपधावृद्धिं पश्चात् कथयन् अस्ति, प्रायः क्रमेणैव कथयन् स्यात्, अथवा यथाशास्त्रप्राप्तिमेव कथयन् स्यात्, यथाशास्त्रप्राप्ति एव कथयन् स्यात्। उपधावृद्धौ पाकशब्दः इति कथयति। अग्रे कथयति सुशोभनः। सु अर्थात् शोभनः, शोभनः अर्थात् शोभनार्थे सु इति उपयुज्यते। सुपाकः यस्याः सा सुपाका। एवं खलु। कथयति स्वार्थे कः नाम सुपाका इति शब्दात् स्वार्थे कः प्रत्ययः भवति, का स्थितिः सुपाका का। कथयति केणः इति ह्रस्वः सुपाकका, पुनष्टाप् सुपाकका। सुपाकका शब्दः व्याख्याता अपि कथयन् अस्ति, सुपाकका शब्दः अग्रे कथयति अत्र ककारस्य धात्वन्तत्वात् नाम ककारः यः वर्तते सः धातोः अन्ते वर्तते, ततः परस्य अकारस्य नेत्वविकल्पः, ततः परतः यः अकारः वर्तते तस्य अकारस्य इत्वविकल्पः न भवत्येव। सम्यक्। किन्तु कथयति किन्तु प्रत्ययस्थात्कात् इति नित्यमित्वमिति भावः, तेन नित्यदैव अत्र इत्वं भवति इति उच्यते। समीचीनम् इति कश्चन विशेषः अत्र वर्तते। अग्रे तर्हि अस्य वार्तिकस्यापि उदाहरणद्वयम् अस्माभिः अत्र दृष्टं। सम्यक्। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। तत्र
अग्रिमं यत् सूत्रं पठ्यमानं वर्तते तत् विकल्पेन इत्वविधानं करोति। सम्यक्। अपि च एवं विकल्पेन इत्वविधानपूर्वकं सैद्धान्तिकाः अपि विचाराः अस्माभिः अस्मिन् सूत्रे कतिपये श्रोतव्याः वर्तन्ते। एवं खलु? अतः तत्र अस्माभिः सूत्रमिदम् अधुना पठ्यते। सूत्रं वर्तते एवं: भस्त्रैषाजाज्ञाद्वास्वानञ् पूर्वाणामपि इति। तत्र सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः। भस्त्रैषाजाज्ञाद्वास्वा इति एकं पदं भवति। अत्र विभक्तिः का इति तु ज्ञास्यते। वस्तु षष्ठीविभक्तिः भवति, बहुवचनं भवति, तस्य लोपः वक्ष्यते, नाम आर्षत्वात् लुक् वक्ष्यते व्याख्यात्र। एवं खलु? ततः नै पूर्वाणामपि, नै पूर्वाणाम् इत्यत्र इदं पदमपि तत्र षष्ठीविभक्तेः बहुवचनान्तं भवति। ततः अपि, अपि इति अग्रे पदं भवति, तत्पदम् अव्ययपदं भवति इति स्मर्तव्यं। नाम एतेषां पदानां विशेषः विभक्तिनिर्देशः यः वर्तते, सः विभक्तिनिर्देशः बुद्धौ स्थापयामः। तं विभक्तिनिर्देशं बुद्धौ स्थापयामः। अस्तु, व्याख्याता कथयति: यकपूर्वत्वाभावात् उदीजाम् इत्यप्राप्तौ वचनमिदम्। एवं खलु? नाम अत्र केचन शब्दाः पठिताः वर्तन्ते। तत्र व्याख्याता कथयिष्यत्येव। स्वेत्यन्तम् इत्यतः अनन्तरं कथयिष्यति। पश्यन्तु, मूल्यं व्याख्यां पश्यन्तु। भस्त्रा एषा अजाज्ञा द्वास्वा येषां षण्णां द्वन्द्वः। सम्यक्। द्वन्द्वसमासः अस्मिन् पदे भवति। मानवः भस्त्रा च एषा च अजा च ज्ञा च द्वा च स्वा च, एवं विग्रहः क्रियते। भस्त्रैषाजाज्ञा द्वा स्वाः तेषां, भस्त्रैषाजाज्ञा द्वा स्वानां। परन्तु अत्र षष्ठ्याः लुक् वर्तते। कथयति व्याख्याता: यकपूर्वत्वाभावात् उदीचाम् इत्यप्राप्तौ वचनं। नाम एषु शब्देषु ये शब्दाः अत्र सूत्रे परिगणिताः, तेषु आ इत्येतस्य यकपूर्वकत्वं नास्ति। एवं खलु? अतः उदीचामातस्थाने यकपूर्वायाः इत्यनेन सूत्रेण तत्र इत्वं न प्राप्तं भवति। अतः इदं वचनम् अत्र आरब्धम् इति भावः। सम्यक्। कथयति: स्वेत्यन्तम् इति मूले सूत्रार्थः द्रष्टव्यः। स्वेत्यन्तं लुप्तषष्ठीकं पदं, नाम भस्त्रैषाजाज्ञा द्वा स्वा इति तदेव व्याख्याता कथयन्नस्ति। भस्त्रा एषा अजा ज्ञा द्वा स्वा येषां षण्णां द्वन्द्वः। एवं खलु? एते षडपि ये वर्तन्ते तेषु द्वन्द्वः वर्तते। कथयति अग्रे: ततः षष्ठ्याः आर्षो लुक्, नाम षष्ठ्यन्ततया अपि अत्र विग्रहः कथं युज्यते इति मया उक्तम् एव खलु। नाम आदौ इतरेतरयोगद्वन्द्वः भवति, ततः षष्ठ्यन्ततया वयं वचनं कथयामः इति। तस्याः आर्षो लुक्, नाम आर्षत्वात् लुक् भवति इति भावः। कथयति: भस्त्रैषाजाज्ञा द्वास्वानाम् इति विवक्षितमिति भावः। नाम वस्तुतः षष्ठीविभक्तेः बहुवचनं तत्र विवक्षितम् अस्ति, परन्तु तत्र विभक्तिलोपः एव सूत्रकारेण कृतः दृश्यते इति भावः।
सम्यक्। ततः आम् उदाहरणानां विषये उच्यते। येषामिति मूले पश्यामः। नैव आदौ सूत्रार्थः एव उच्यमानः अस्ति वा। येषाम् अतः इद्वा स्यात्। येषां केषां भस्त्रादीनाम् इति भावः। नाम ये भस्त्रादयः अस्मिन् सूत्रे परिगणिताः तेषाम् इत्यर्थः। अग्रे उच्यते अत इद्वेति। नाम येषाम् इत् इति विकल्पेन स्यात् इति भावः। एवं खलु। अतः सूत्रार्थः दृष्टः। अग्रे अत्र कश्चन सैद्धान्तिकः विचारः वर्तते। किमस्ति इति चेत् कथयति येषामिति नैव अत इद्वा इत्यपि कथितं खलु। येषामिति अत इद्वा नाम अत इद्वा स्यात् पूर्वसूत्रात् उदीचाङ्ग्रहणस्य प्रत्यस्तात्कात् इति सूत्रात् इदिति जानुवृत्तेरिति भावः। अस्तु सूत्रार्थः सम्पन्नः। अधुना तदेव अग्रे तत्र सिद्धान्तः कश्चन द्रष्टव्यः वर्तते। व्याख्याता तदेव मूले यः सिद्धान्तः उक्तः तस्य सिद्धान्तस्य अवगमनाय तत्र टीकाम् अथवा व्याख्यां कुर्वन्नस्ति। अग्रे कथयति पश्यन्तु। ननु अन्तरङ्गत्वात् तदन्तविधौ भस्त्रादिशब्दान्तानामिति लभ्यते। एवं खलु। अङ्गाधिकारे इदं सूत्रं वर्तते। तदाङ्गाधिकारे तस्य च तदन्तस्य च इति खलु वयं कथयामः। अतः तदन्तविधिः अपि अत्र भवितुम् अर्हति। तदेव कथयति ननु आङ्गत्वात् तदन्तविधौ भस्त्रादिशब्दान्तानाम् इति लभ्यते। भस्त्रादयः ये शब्दाः वर्तन्ते येषाम् अन्ते वर्तन्ते तदन्तानाम् इति अर्थः लब्धः भवति। कथयति व्यपदेशीवत्वेन केवलानामपि लभ्यते। नाम कश्चन भस्त्रा इति शब्दः एव वर्तते, सः अन्ते कस्य नास्ति, तर्हि व्यपदेशीवद्भावेन तदेव अयं मे ज्येष्ठः, अयं मे मध्यमः, अयं मे कनियान् इति भाष्ये तत्र उदाहृतं वर्तते खलु। अतः तत्र तदेव नाम केवलानामपि अत्र ग्रहणं भवति इति भावः। कथयति तदन्तविधिनैवेति मूले उच्यते। किमुच्यते तदन्तविधिनैव सिद्धे नञ् पूर्वाणामपि इति स्पष्टतार्थम् इति। नाम तदन्तविधिना एव अपेक्षितस्य अर्थस्य लाभः भवति खलु। अतः नञ् पूर्वाणामपि इति स्पष्टतार्थं। तथापि सूत्रे नञ् पूर्वाणाम् अपि इति उक्तं तद् स्पष्टार्थं भवति। नाम स्पष्टतया विषयः अवगतः भवतु तदर्थं भवति इति भावः। एवं खलु इति अस्ति विशेषः। इति प्राप्तौ अग्रे नञ् पूर्वाणामेव इति नियमार्थं कुतः ननु पुनः पठन्नस्मि तदन्तविधिनैव इति। ततः अग्रे ननु तदन्तविधिना भस्त्रादिशब्दानां नञ् पूर्वाणामपि अनञ् पूर्वाणामपि प्राप्तौ नञ् पूर्वाणामेव इति नियमार्थं नञ् पूर्वग्रहणम् इति सूत्रार्थः उक्तः खलु। स्वेत्यन्तं लुप्तषष्ठीकं येषाम् इद्वा स्यात् इति। नाम एते ये शब्दाः वर्तन्ते एतेषाम् इत् भवति इति। नञ् पूर्वाणामपि इति उक्तं। तर्हि नञ् पूर्वाणां तदन्तविधिना एव तत्र नञ् पूर्वाणां वा अनञ् पूर्वाणाम् इति सर्वविधस्यापि अर्थः लब्धः भवति। परन्तु नञ् पूर्वाणामेव एतेषां भस्त्रादीनां तत्र तदेव इत्त्वं विकल्पेन स्यात्
न तु अन्येषाम् इति नियमार्थं तत्र पूर्वग्रहणं कृतं वर्तते। नै पूर्वाणाम् इति कथयति। तथा सति केवलानां भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः स्यात् इति अपि शब्दः इति व्याख्यातुम् उचितम् इति चेत् न। अतः नाम अपि शब्दः यः वर्तते नाम केवलानां भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः नाम तर्हि तु नैपूर्वाणाम् एव तत्र इत्वं स्यात्, इत्वविकल्पः स्यात्। केवलाः ये भस्त्रादयः शब्दाः वर्तन्ते तेषां तु इत्वं न स्यात्। तदेव उक्तं खलु। तथा सति केवलानां भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः, केवलात् भस्त्र इति शब्दात् इत्वविकल्पः न स्यात्। भस्त्रान्तस्य तु स्यात्। तत्रापि नैपूर्वकस्य भस्त्राद्यन्तस्य एव स्यात् वा न वा? कथयति इति स्यात् इति अपि शब्दः इति व्याख्यातुम् उचितं। नाम एतदर्थं नाम भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः यथा स्यात् तेषां ग्रहणं यथा न स्यात् एतद् वक्तुमेव तत्र अपिशब्दः पठितः। अपिशब्दस्य तत्र पठनम् उचितम् इति चेत् न इत्युच्यते। पुनः पुनः एकवारं पठामः। ननु इत्यतः ननु तदन्तविधिना भस्त्रादिशब्दानां नैपूर्वाणाम् अनैपूर्वाणां च प्राप्तौ नैपूर्वाणामेव इति नियमार्थं नैपूर्वग्रहणं सम्यक्। तथा सति केवलानां भस्त्रादिशब्दानां ग्रहणव्यावृत्तिः स्यात् इति अपिशब्दः इति अपिशब्दः इति व्याख्यातुम् उचितं। नाम एवं रीत्या अपिशब्दस्य अत्र चारितार्थ्यं वक्तव्यम् इति चेत् न। यदि भवता एवं रीत्या अत्र शङ्का क्रियमाणा वर्तते तर्हि तथा न शङ्कनीयं। कुतः न एवं सति निर्भस्त्रिका इत्याद्यसिद्धेः नाम एवं रीत्या यदि अर्थः स्वीक्रियेत तर्हि तु नैपूर्वाणामेव उपलब्धिः भविष्यति इत्वविकल्पार्थम्, अपि च केवलानां भस्त्रादीनामेव च उपलब्धिः भविष्यति इत्वविकल्पार्थं। निर्भस्त्रिका इति यः शब्दः वर्तते नाम यः नैपूर्वः नास्ति न च केवलः नै शब्दः वर्तते तस्मिन् शब्दे अपि भस्त्रिका इति शब्दे अपि इत्वं न स्यात् इति भावः। तदेव उक्तम्। एवं सति निर्भस्त्रिका इत्याद्यसिद्धे नाम निर्भस्त्रका इति तु स्यात् परन्तु निर्भस्त्रिका इत्यादीनां रूपाणां सिद्धिरेव न स्यात् इति तत्र उच्यते। अग्रे कथयति तस्मात् नैपूर्वाणामपि इति स्पष्टार्थमेव इति भाष्ये स्पष्टम्। अतः स्पष्टार्थमेव अस्ति भोः इदं नैपूर्वाणाम् इति। एतेन कस्यचित् निषेधः व्यावृत्तिः इत्यादिकं न लक्षितं वर्तते इति भाष्यकारस्य वचनम् अस्माभिः श्रोतव्यमेव। सम्यक् इत्यस्ति कश्चन विशेषः। अत्र विशेषस्तु अग्रेपि उच्यमानः अस्ति एव। कथयति ननु इत्यतः द्रष्टव्यम्। ननु भस्त्राशब्दस्य नित्यस्त्रीलिङ्गतया अभाषितपुंस्काच्च इत्युत्तरेण एव इत्वविकल्पसिद्धेः भस्त्राग्रहणं व्यर्थम् इत्यत आह इति। मानव अस्य पक्षस्य कथने अपि तदेव नाम वैशिष्ट्यम् अथवा स्वारस्यं तु अस्माभिः द्रष्टव्यमेव। पुनः पठामः। ननु भस्त्राशब्दस्य नित्यस्त्रीलिङ्गतया नाम नित्यस्त्रीलिङ्गे वर्तते अभाषितपुंसकाच्च इति उत्तरसूत्रेण एव इत्वविकल्पसिद्धेः इत्वविकल्पस्य असिद्धिः जायते। भस्त्राग्रहणं व्यर्थं नाम भस्त्रा इति ग्रहणस्य प्रयोजनं तत्र नास्ति खलु इत्युच्यते। इत्यत आह भस्त्राग्रहणम् उपसर्जनार्थम् इति। भस्त्राग्रहणम् उपसर्जनार्थम् इति इत्यतः वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनः पाठः अत्रैव उपसंह्रियते। वयम् अत्रैव मङ्गलम् अधुना कुर्मः। आम्। मुनित्रयीन् नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः 11 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।